ரிஷபலக்னம். ரிஷபலக்னத்தில் பிறந்தவர்கள், ரிஷப ராசியில் பிறந்தவர்கள் கிருத்திகை 2, 3, 4, ரோகிணி, மிருகசீர்ஷம் 1, 2ஆம் பாதம் வரை உள்ள ரிஷபலக்ன ரிஷபராசிக்கு உண்டான மந்திரங்கள். வித்வத்பிஹி சேவிதः சத்பிர்நித்யமத்வேஷராகிபிः ஹிருதயேனாப்யனுஜ்ஞாதோ யோ தர்மஸ்தம் நிபோதத காமாத்மதா ந பிரசஸ்தா நச்சைவைகாஸ்த்யகாமதா காம்யோ ஹி வேதாதிகமः கர்மயோகஸ்ச வைதிகः சங்கல்பமூலக்காமோ வை யஜ்ஞாः சங்கல்பசம்பவாः விருதானி யமதர்மாஸ்ச சர்வே சங்கல்பஜாः ஸ்புருதாः அகாமஸ்ய கிரியா காச்சித் ஸ்ருஷ்யதே நைக கர்கிசித் யத்யதி குருதே கிஞ்சித் தத்தத் காமஸ்ய சேஷ்டிதம் தேஷு சம்யக் வர்த்தமானோ கச்சத்யமரலோகதாம் யதா சங்கல்பிதாம்ச்சைக சர்வான் காமான் சமஸ்னுதே வேதோகிலோ தர்மமூலம் ஸ்மிருதிசீலே ச தத்விதாம் ஆச்சாரஸ்சைவ சாதூனாமாத்மனஸ்துஷ்டிரேவ ச ய கஸ்சித் கஸ்யச்சித் தர்மோ மனுனா பரிகீர்த்திதः स सर्वो अभिहितो वेदे सर्वज्ञानमयो हिषः सर्वं तु समवेक्ष्यैदं निखिलं ज्ञानचक्षुषा श्रुतिप्रमाण्यतो विद्वान् स्वधर्मे निविशेत वै श्रुतिस्मृत्योदिदं धर्ममनुतिष्ठन् हि मानवः इहकीर्तिमवाप्नोति प्रेत्य चानुत्तमं सुखम् श्रुतिस्तु वेदो विज्ञेयो धर्मशास्त्रं तु वै स्मृतिः ते सर्वार्थेष्वमीमांस्येताभ्यां धर्मो हि निर्बभौ योऽवमन्येत ते मूले हेतुशास्त्राश्रयाद्विजः स साधुभिर्बहिष्कार्यो नास्तिको वेदनिन्दकः वेदस्मृतिः सदाचारः स्वस्य च प्रियमात्मनः ஏதச்சதுர்விதம் பிராகுகுः சாட்சாத் தர்மஸ்ய லக்ஷணம் அர்த்தகாமேஷ்வசக்தானாம் தர்மஜானம் விதீயதே தர்மம் ஜிக்ஞாசமானானாம் பிரமாணம் பரமம் ஸ்ருதி ஸ்ருதித்வைதம் து யத்ர ஸ்யாத் தத்ர தர்மாவுபௌ ஸ்மிருதௌ உபாவபீஹீதௌ தர்மௌ சம்யகுக்தௌ மனிஷிபிः उदिते अनुदिते चैव समयाद्युषिते तथा सर्वथा वर्तते यज्ञ इति यं वैदिकी श्रुतिः निषेकादिः समासानान्तो मन्त्र्यस्योदितो विधिः तस्य शास्त्रे अधिकारो अस्मिन् ज्ञेयो नान्यस्य कस्यचित् सरस्वती दृसत्वत्योर्देवनत्योर्यदन्तरम् तं देव निर्मितं देशं ब्रह्मावर्तं प्रचक्षते तस्मिन् देशे य आचारः पारम्पर्यक्रमागतः वर्णानां सान्तरालानां स सदाचार उच्यते कुरुक्षेत्रं च मद्याश्च पञ्चालाः सूरसेनकाः एष ब्रह्मर्षिदेशो वै ब्रह्मावर्तादनन्तरः एतत्ते सप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इमवद् विन्त्ययोर्मध्यं यत्प्राग्विनशनादपिः प्रत्यगेव प्रयागाश्च मध्यदेशप्रकीर्तितः आसमुद्रात् वै पूर्वादा समुद्राश्च पश्चिमात् तयोरेवान्तरं गिर्योरार्यावर्तं विदुर्बुधाः कृष्णसारस्तु चरति मृगो यत्र स्वभावतः सज्ञेयो यज्ञियो देशो म्लेश्च देशस्त्वतः परः एतान् देशान् संश्रयेरन् प्रयत्नतः शूद्रस्तु यस्मिन् कस्मिन् वा निवसेद् वृत्तिकर्षिता
एषा धर्मस्य वो येनिः समासेन प्रकीर्तिता सम्भवश्चास्य सर्वस्य वर्णधर्मान्निबोधत वैदिकैः कर्मभिः पुण्यैर्निषेकादिर्द्विजन्मनां कार्यः शरीरसंस्कारः पावनः प्रेत्यचैकचः गार्भैर्होमैर्जातकर्मः सौडमञ्जिनीबन्धनैः वैजिकं गार्भिकं चैनं द्विजानामपमृज्यते स्वाध्यायने वृतैर्होमैस्त्रैविद्येनेज्यया सुतैः महायज्ञैश्च यज्ञैश्च ब्राह्मीयं क्रियते तनुः प्राङ्नाभिवर्धनात् पुंसो जातकर्म विधीयते मन्त्रवत्प्राशनं चास्य हिरण्यमधुसर्पिषाम् नामधेयं दशं यां तु द्वादश्यां वा अस्य कारयेत् पुण्यतिथौ मुहूर्ते वा नक्षत्रे वा गुणान्विते मङ्गल्यं ब्राह्मणस्य स्यात् क्षत्रियस्य बलान्वितं वैश्यस्य धनसंयुक्तं शूद्रस्य तु जुगुप्सितम् सर्मवद्ब्राह्मणस्य साद्राज्ञो रक्षासमन्वितं राज्ञा वैश्यस्य पुष्टिसंयुक्तं शूद्रस्य प्रेष्यसंयुतं स्त्रीणां सुगौत्यमक्रूरं विस्पष्टार्थं मनोहरं मङ्गल्यं दीर्घवर्णान्तमाशीर्वादाभिधानवत् चतुर्थे मासी कर्तव्यं शिशोर्निष्क्रमणं गृहात् षष्ठे अन्नप्राशनं मासी यद्वैष्टं मङ्गलं कुले चूडाकर्म द्विजातीनां सर्वेषामेव धर्मतः प्रथमे अब्दे तृतीये वा कर्तव्यं श्रुतिचोदनात् गर्भाष्टमे अब्दे कुर्वीद ब्राह्मणस्योपनायनं गर्भादेकादशे राज्ञो गर्भाद्द्वादशे विशः ब्रह्मवर्चः समाकस्य कार्यो विप्रस्य पञ्चमे राज्ञो बलार्दिनः षष्ठे वैश्यस्यैहार्तिनो अष्टमे आषोडशात् ब्राह्मणस्य सावित्री नातिवर्तते आद्वाविंशाक्षत्रबन्धोरा चतुर्विंशतेर्विशः अत ऊर्ध्वं त्रयोप्येते यथा कालमसंस्कृताः सावित्री पतिता भ्रात्या भवन्त्यार्य विगर्हिताः नैतैरपूतैः विधिवता पद्यभिः कर्गिचित् ब्राह्मण्यौनां च सम्बन्धान्नाचरेत् ब्राह्मणः सकः कार्ष्णरौरवभास्तानि चर्माणि ब्रह्मचारिणः वसीरन्नानुपूर्व्येण सानक्षौमाभिकानि च मौञ्जी त्रिवृत्समाश्लक्ष्णा कार्या विप्रस्य मेखला क्षत्रियस्य तु मौर्वीज्या वैश्यस्य सनतान्तवी मुञ्जालाभे तु कर्तव्यागा कुशास्पन्दकबल्वशैः त्रिवृता ग्रन्थिनैकेन त्रिभिः पञ्चभिरेव वा कार्पासमुपवीतं स्याद्विप्रस्यौद्ववृतं त्रिवृत् सनसूत्रमयं राज्ञो वैश्यस्या विकसौत्क्रियम् ब्राह्मणो बैल्बबालासौ क्षत्रियो वाटकादिरौ पैलवौदुम्बरौ वैश्यो दण्डानर्हन्ति धर्मतः केशान्तिको ब्राह्मणस्य दण्डकार्यप्रमाणतः ललाटसंविदो राज्ञः स्यात्तु नाशान्तिको विशः सृजवस्ते तु सर्वे स्युरव्रणाः सौम्यदर्शनाः अनुद्वेगकरानूणां सत्त्वजो नग्निदूषिताः प्रतिगृह्येप्सितं दण्डमुपस्थाय च भास्करं प्रदक्षिणं परीत्याग्निं चरेत् भैक्षं यथाविधि भवत्पूर्वं चरेत् भैक्षमुपनीतो द्विजोत्तमः भवन्मध्यं तु राजन्यो वैश्यस्तु भवदुत्तरम् मातरं वा स्वसारं वा मातुर्वा भगिनीं निजां भिक्षेद भिक्षां प्रथमं याचैनं नापमानयेत्
समागृत्य तु तद्वैक्षं यावदन्न मायया यावदर्थं निवेद्य गुरवे अश्नीयादाचम्य प्राङ्मुखशुचिः आयुष्यं प्राङ्मुखो भुङ्क्ते यशस्यं दक्षिणामुखः श्रियं प्रत्यङ्मुखो भुङ्क्ते रुदं भुङ्क्ते ह्युदङ्मुखः उपसृज्य द्विजो नित्यमन्नमद्यात्समाहितः भुक्त्वा सौपसृसेत् सम्यगद्भिक्कानि च संसृसेत् पूजयेत सनं नित्यमद्याच्चैतदकुत्सयन् दृष्ट्वा हृष्येत् प्रसीदेश्च प्रतिनन्देश्च सर्वशः पूजितं यः सनं नित्यं बलमूर्जं च यच्छति अपूजितं तु तद्भुक्तमुपयं नाशयदिदं नौचिष्टं कस्य चित्तत्यान्नात्यादे दत्तदान्तरा न चैवात्यः सनं सुकुर्यान्न चौसिष्ट क्वचित् व्रजेत् अनारोग्यमनायुष्यमस्वर्ग्यं चादिभोजनम् अपुण्यं लोकविद्विष्टं तस्मात् तत्परिवर्जयेत् ब्राह्मणे विप्रस्तीर्थेन नित्यकालमुपस्पृशेत् कायत्रैदशिकाभ्यां वाणपित्येन कदाचन अंगुष्टमूलस्य तले ब्राह्मं तीर्थं प्रचक्षत कायमङ्गुलीमूले अग्रे देवं पित्यं तयोरधः श्रीराचा मेधभः पूर्वं त्रिभिः मुखं कानी चैव स्पृशेदत्विरात्मानं शिरयेव च अनुष्णाभिरेभेनाभिरद्भिस्तीर्थेन धर्मविद् शौचेप्सु सर्वदा अचामेदगान्ते प्रागुदङ्मुखः हृत्काभिः पूयते विप्रः कण्टकाभिस्तु भूमिपः वैश्योद्भिः प्रासिताभिस्तु शूद्रः स्पृष्टाभिरन्तदः उद्धृते दक्षिणे पाणावुपवीत्य द्विजः सव्ये प्राचीना वीदी निवीदी कण्डसज्जने मेकलामजिनं दण्डमुपवीदं कमण्डलुम् अप्सु प्रास्य विनष्टानि गृह्णीतान्यानि मन्त्रवत् केशान्तकः षोडशे वर्षे ब्राह्मणस्य विधीयते राजन्यबन्धोद्वाविंशे वैश्यस्य द्वयतिगे मतः अमन्त्रिका तु कार्यय्यं श्रीनामावृतशेषतः संस्कारार्थं शरीरस्य यथा कालं यथा क्रमं वैवाहिको विधिः स्त्रीणां संस्कारो वैदिकस्मृतः पतिसेवा गुरौ वासो गृहार्थो अग्निपरिक्रिया एष प्रोक्तो द्विजातीनामौपनायनिको विधि उत्पत्तिर्यज्ञः पुण्यकर्मयोगं निबोधत उपनीयं गुरुशिष्यं शिक्षये शौचमादितः आचारमग्निकार्यं च सन्त्योपासनमेव च अध्येष्यमानस्त्वाचान्तो यदा शास्त्रमुदङ्मुखः ब्रह्माञ्जलिकृतो अद्याप्यो लघुवासा जिदैन्द्रियः ब्रह्मारम्भे अवसाने च पादौ ग्राह्यौ गुरोः सदा संहत्यगस्तावद्येयं सखि ब्रह्माञ्जलिः स्मृतः व्यत्यस्तपाणिना कार्यमुपसङ्ग्रहणं गुरोः सव्येन सव्यस्प्रष्टव्यो दक्षिणेन च दक्षिणः अध्येष्यमानं तु गुरुर्नित्यकालमतन्त्रितः अधीष्ववो इति ब्रूयात् विरामोऽस्त्विदिचारमेत् ब्रह्मणः प्रणवं कुर्यादाता वन्दे च सर्वदा स्रवत्यनोऽङ्कृतं पूर्वं परस्ताश्च विशीर्यतिः प्राक्कूलान् पर्युपासीनः पवित्रैश्चैव पाविदः प्राणायामैस्त्रिभिः पूतस्तद ओङ्कारमर्गति अकारं चाप्युकारं च मकारं च प्रजापतिः वेदत्रयान्निरदुगत्पूर्भुवगः स्वरिति दीचः तृप्य एव तु वेदेऽप्यपादं पादमदुदुगत् तदित्यर्चोऽस्याः सावित्याः परमेष्ठी प्रजापतिः एतदक्षरमेधां च जवन्न व्याकृतिपूर्विकां सन्त्ययोर्वेदवित्विप्रो वेदपुण्येन युज्यते सहस्रकृतवस्त्वप्यस्य बहिरेधत्रिकं द्विजः
मगधोऽप्येन सोमासात्पचैवायुर्विमुच्यते एतया रुचापि संयुक्तः काले च क्रियया स्वया ब्रह्मक्षत्रियविद्यो निर्गर्हणानां याति साधुषु ओङ्कारपूर्विकास्तिस्रो महाव्याहृतयो अव्ययाः त्रिपदा चैव सावित्री विज्ञेयं ब्रह्मणो मुखम् यो अधीते अगण्यगण्येतां त्रीणि वर्षान् यदन्त्रितः स ब्रह्म परमव्येति वायुभूतः कमूर्तिमान् एकाक्षरं परं ब्रह्म प्राणायामः परं तपः सावित्र्यास्तु परं नास्ति मौनाः सत्यं विशिष्यते चरन्ति सर्वा वैदिक्यो जुहोति यजति क्रियाः अक्षरं दुष्करं न्यायं ब्रह्मचैव प्रजापतिः विधियज्ञाज्ञपयज्ञो विशिष्टो दशभिर्गुणैः उपांशु स्यात् शतगुणकः साहस्रो मानसस्फुटः ये पाकयज्ञागा चत्वारो विधियज्ञः समन्विताः सर्वे ते जपयज्ञस्य कलां नार्गन्ति षोडशीं जप्येनैव तु संसिद्ध्येद्ब्राह्मणो नात्र संशयः कुर्यादन्यन्न वा कुर्यान्मैत्रो ब्राह्मण उच्यते इन्द्रियाणां विचरदां विषयेष्वपहारिषु सम्यवेयत्रमादिष्ठेत् विद्वान् यन्तैव वाजिनाम् एकादशेन्द्रियाणि याहुर्यानि पूर्वे मनीषिणः तानि सम्यक् प्रवक्ष्यामि यथा वदनुपूर्वशः श्रोत्रं त्वक्चक्षुषी जिह्वा नासिका चैव पञ्चमी पायूपस्तंगस्तपादं वाक्चैव दशमी स्फुता बुद्धीन्द्रियाणि पञ्चैषां श्रोत्रादीन्यणुपूर्वशः कर्मेन्द्रियाणि पञ्चैषां पाय्वादीनि प्रचक्षते एकादशं मनो ज्ञेयं स्वगुणेन उभयात्मकं यस्मिन् जिते जिता वेदौ भवतः पञ्चगौ गणौ इन्द्रियाणां प्रसङ्गेन दोषं रुच्यद्य संशयं संनियम्य तु तान्येव तदगः सिद्धिं निगच्छति न जातु कामकामानाम् उपभोगेन साम्यति अविशा कृष्णवर्त्मैव भूय एवाभिवर्तते यश्चैतान् प्राप्नुयात् सर्वान् यश्चैतान् केवलां त्यजेत् प्रापणात् सर्वकामानां परित्यागो विष्यते न तदैतानि शक्यन्ते संनियन्तुमसेवया विषयेषु प्रजुष्टानि यथा ज्ञानेन नित्यसः वेदात्यागश्च यज्ञाश्च नियमाश्च तवांसि च न विप्रदुष्टभावस्य सिद्धिं गच्छति गर्गिचित् श्रुत्वा स्पृष्ट्वा सदृष्ट्वा च भुक्त्वा क्रात्वा च यो नरः न गृह्यति क्लायति वास विज्ञेयो जितैन्द्रियः इन्द्रियाणां तु सर्वेषां यद्येकं क्षरतीन्द्रियं तेनास्य क्षरति प्रज्ञाकृते पादादिबोधकं वसे कृत्वेन्द्रियग्रामं संयम्यच्च मनस्तथा सर्वान् संसादये दर्दानक्षिण्वन् योगदस्तनुम् पूर्वां सन्ध्यां जपं तिष्ठेत् सावित्रीमा अर्कदर्शनात् पश्चिमां तु समासीनः सम्यक् वृक्षविभावनात् पूर्वां सन्ध्यां जपं तिष्ठन्नै शमेनो व्यपोहति पश्चिमां तु समासीनो मलं गन्ति दिवाकृतं न तिष्ठति तु यः पूर्वां नौवास्ते यश्च पश्चिमां स सूत्रवद्बहिष्कार्यः सर्वस्माद्विकर्मणः अपां समीपे नियतो नैत्यगं विधिमास्तितः सावित्रीमप्यधीत कत्वा अरण्यं समाहितः वेदोपकरणे चैव स्वाध्याये चैव नैद्यके नानुरोधो अस्त्यनध्याये होमन्त्रेषु चैव हि नैत्यके नास्त्यनध्यायो ब्रह्मसत्रं हि तद् स्मृतं ब्रह्माहुतिकुतं पुण्यमनध्याय वषट्कृतं यस्वाध्यायवदीते अब्दं विधिना नियतः शुचिः तस्य नित्यं शरद्येषु पयोदधि कृतं मधुः अग्नीन्दनं पैक्षचर्या मदशय्यां गुरोर्गिदम् आ समावर्तनात् कुर्यात् कृतोपणयनोद्विजः
आचार्यपुत्र शुश्रूषुर्जानदो दार्भिकशुचिः आप्तसक्तोऽर्थदसाधुस्व अध्यात्यादसधर्मदग नापृष्टः कस्यचिद्ब्रूयान्न चान्यायेन पृच्छदग जानन्नभिः मेधावी जडवल्लोक आचरेत् अधर्मेण च यप्रागयश्चाधर्मेण पृच्छति तयोरन्यतरप्रैति विद्वेषं वा अधिगच्छति धर्मार्थौ यत्र न स्यादां शुश्रूषा अपि तत्पिता तत्र विद्या न वक्तव्या शुभं बीजमिव उषरे विद्यैव समं कामं मत्तव्यं ब्रह्मवादिना आपत्यभिः घोरायां न द्वेनामिरिणे वपेत् विद्या ब्राह्मणमेत्यागसेवतिस्तेऽस्पि रक्षमाम् असूयका यमां मातास्तदास्यां वीर्यवत्तमाः यमेव तु शुचिं विद्यान्नियतब्रह्मचारिणं विद्यानियतं ब्रह्मचारिणं तस्मै मां ब्रूहि विप्राय निधिपाय प्रमादिने ब्रह्मयस्त्वननुज्ञातमदीयानादवाप्नुयात् स ब्रह्मस्तेय संयुक्तो नरकं प्रतिपद्यते लौकिकं वैदिकं वापि तदा आध्यात्मिकमेव वा आददीत यदो ज्ञानं तं पूर्वमभिवादयत् सावित्री मात्रसारो अपि वरं विप्रसूयन्त्रिदग नायन्त्रिदस्त्रिवेदो अपि सर्वासि सर्वविग्रहीः शय्या आसने अद्याचरिते श्रेयसा न समाविशेत् शय्या आसनस्तच्चैवेनं प्रत्युत्थायाभिवादयेत् ऊर्ध्वं प्राणाद्युद्ग्रमन्ति यूनस्तविर आयतिः प्रत्युत्थानाभिवादाभ्यां पुनस्तान् प्रतिपद्यते अभिवादनशीलस्य नित्यं वृत्तोपसेविनः चत्वारिदस्य वर्धन्ते आयुर्धर्मो यशोबलम् अभिवादात् परं विप्रो ज्ञायां समभिवादयन् असौ नामाकमस्मीति स्वं नाम परिकीर्तयेत् नामधेयस्य ये केचिदभिवादं न जानते तान् प्राज्ञो अगमिति ब्रूयास्त्रियः सर्वास्तदैव च वो सप्तं कीर्तयेदन्ते स्वस्य नाम्नो अभिवादने नाम्नां स्वरूपभावो हि भो भाव ऋषिभिः स्मृतः आयुष्मान् भव सौम्यदि वास्यो विप्रो अभिवादने अकारच्चास्य नाम्नो अन्ते वास्य पूर्वाक्षरप्लुतः यो न वेत्त्यभिवादस्य विप्रप्रत्यभिवादनं नाभिवाद्यस्य विदुषा यदा सूत्रस्तथैव सः ब्राह्मणं कुशलं पृच्छ्य क्षत्रबन्धुमनामयं वैश्यं क्षेमं समागम्य सूत्रमारोग्यमेव च अवाच्यो दीक्षितो नाम्ना यवीयानपि यो भवेत् भो भवत् पूर्वकं त्वेनमभिभाषेत धर्मविद् परपत्नी तु या स्त्री स्यात् सम्बन्धा च योनितः तां ब्रूयात् भवतीत्येवं सुभगे भगिनीति च मातुलांश्च पितृव्यांश्च स्वसुरान् वृद्विजो गुरून् असावगमिति ब्रूयात् प्रत्युत्थाय यवीयसः मातृस्वसा मातुलानि स्वश्रूरथ पितृस्वसा सम्पूज्या गुरुपत्नी वत्समास्ता गुरुभार्यया भ्रातुर्भार्य उपसंग्राह्या स्वर्णा अगण्यगण्यपि विप्रोष्य धूपसंग्राह्याज्ञादिसम्बन्धी योषितः पितृभगिन्यां मातुश्च ज्ञायस्यां च स्वसर्यपिः मातृवद्वृद्धिमादिष्टेन्माता ताप्यो गरीयसी दशाब्दाख्यं पौरसख्यं पञ्चाब्दाख्यं कलाभृतां त्र्यप्तपूर्वं श्रोत्रियाणां स्वल्पेनापि स्वयोनिषु ब्राह्मणं दशवर्षं तु शतवर्षं तु भूमिपं पिता पुत्रो विजानीयात् ब्राह्मणस्तु तयो पिताः वित्तं बन्धुर्वयः कर्म विद्या भवति पञ्चमी एतानि मान्यस्थानानि गरीयो यत्यदुत्तरम् पंचानां त्रिषु वर्णेषु भूयांसि गुणवन्दिचगा यत्र स्युषो अत्र मानार्गः सोत्रो अपि दशमीं कतका चक्रिणो दशमेस्तस्य रोहिणो वारिणः स्त्रियाः स्नातकस्य च राज्ञस्य बन्ता देयो वरस्य च
तेषां तु समवेदानां मान्यौ स्नातकपार्थिवौ राजस्नातकयोश्चैव स्नातको नृपमाणभाग् उपनीयत्तु यसृष्ट्यं वेदमध्यापयद्विजग सङ्कल्पं सकल्पं स रहस्यं च तमाचार्यां प्रचक्षतेः एकदेशं तु वेदस्य वेदाङ्गान्यपि वा पुनः योऽध्यापयति वृद्ध्यर्थमुपाध्याय स उच्यते निषेकादीनि कर्माणि यः करोति यदाविधि सम्भावयति चान्नेन स विप्रो गुरुरुच्यते अज्ञादेयं पाकयज्ञानग्निष्टोमादिकान् मकाने यः करोति वृतो यस्य स तद्यद्विगिगोच्यते य आवृणोत्यवितलं ब्रह्मणा श्रवणाबुभौ स माता स पिता ज्ञेयस्तं न दृग्येत्कदाचनः उपाध्यायान्तसाचार्य आचार्याणां सदं पिता सहस्रं तु पितॄन् माता गौरवेणाधिरिच्यते उत्पादक ब्रह्मदात्रोर्गरीयान् ब्रह्मदपिता ब्रह्मजन्मकि विप्रस्य प्रत्यक्षैक शाश्वतं कामान् माता पिता चैनं यदुत्पादयतोऽभितः सम्भूतिं तस्य तां विद्याद्यद्यो नाभिजायत आचार्यस्त्वस्य मां जातिं विधिवद्वेदपारगः उत्पादयति सा विद्या सा सत्या सा अजरा अमराः अल्पं वा बहु वा यस्य सुतस्य उपकरोति यः तमपीह गुरुं विद्याश्रुतोपक्रियया तया ब्राह्मस्य जन्मणः कर्ता स्वधर्मस्य च शासिता बालो अपि विप्र वृद्धस्य पिता भवति धर्मदः अध्यापयामास पितॄन् शिशुराङ्गिरसः कविः पुत्रगा इति गौवाच ज्ञानेन परिगृह्यतान् ते दमर्थमपृच्छन्द देवानागतमन्यवः देवाश्चैदान् समेद्यौ शून्यायं शुश्रूक्तवान् अज्ञो भवति वै बालः पिता भवति मन्त्रदः अज्ञं हि बालमित्याहुः पितेत्यवतु मन्त्रदम् न हायनैर्न पलिदैर्न वित्तेन बन्धुभिः हृयचक्रिरे धर्मं यो नोचानः सनो मघाने विप्राणां ज्ञानदो ज्यैष्ठ्यं क्षत्रियाणां तु वीर्यतः वैश्यानां धान्यधनदः सूत्राणामेव जन्मतः न तेन वृद्धो भवति येनास्य फलितं शिरः यो वै वा अप्यदीयानस्तं देवास्तविरं विदुः यदा काष्ठवयोगस्ति यदा चर्ममयो मृगः यश्च विप्रो नदीयानस्त्रयस्तेनामभिप्रतिः यदा षण्डो अबलस्त्रीषु यदा गौर्गवी चापलाः यदा चाज्ञे अपलं दानं तदा विप्रो अनृचो अपलः अहिंसयैव भूतानां कार्यं श्रेयो अनुशासनं वाक्चैव मुद्रा श्लक्नो प्रयोज्या धर्ममिच्छताः यस्य वाङ्मनसि शुद्धे सम्यक् गुप्ते च सर्वदाः स वै सर्वमवाप्नोति वेदान्तोपगतं फलम् नारुन्दुदगः स्यादार्थोऽपि न परत्रोगकर्मतीः यया अस्योद्विजते वाचा नालोक्यां तामुदीरयेत् सम्मानात् ब्राह्मणो नित्यमुद्विजेत विषादि वा अमृतस्यैव चाकाङ्क्षेदवमानस्य सर्वदाः सुखं यवमदगस्येदे सुखं च प्रतिबुध्यते सुखं चरति लोके अस्मिन्नवमन्ता विनश्यति अनेन क्रमयोगेन संस्कृतात्मा द्विजशनैः गुरो वसन्न सञ्चिनुयात् ब्रह्ममादिगमिगं तपः तपोविशेषैः विविधैः व्रतैश्च विदुजोदितैः वेदकृष्णो अधिगन्तव्यः सरहस्योद्विजन्मनाः वेदमेव सदा अभ्यस्य तपस्तप्यन् द्विजोत्तमः वेदाभ्यासो हि विप्रस्य तपः परमिह उच्यते आगैव स नगाग्रेप्य परमं तप्यते तपः यस्रग्भवीद्विजो अधीते स्वाध्यायं शक्तिदोन्वगम् यो नदीद्यद्विजो वेदमन्यत्र कुरुते श्रमं स जीवन्नेव शूद्रत्वमासु गच्छति सान्वयः मातुरग्रे अधिजननं द्वितीयं मञ्जिबन्धने तृतीयं यज्ञदीक्षायां द्विजस्य स्तुतिचोदनात्
तत्र यद्ब्रह्मजन्मास्य मौञ्जीबन्धनच्चिह्नितं तत्रास्य माता सावित्री पिता द्वाचार्य उच्यते वेदप्रधानादाचार्यं पितरं परिचक्षते न यस्मिन् कर्म किञ्चिदा मौञ्जीबन्धनात् नाभिव्याकारयेत् ब्रह्मस्वदानी नयनाद्रुते सूत्रेण हि समस्तावद्यावद्वेदेन जायते कृतोपनयनस्यात्यवृतादेश न विष्यते ब्रह्मणोऽग्रगणं चैव क्रमेण विधिपूर्वकं यद्यस्य विहितं चर्म यत्सूत्रं या च मे कला यो दण्डो यच्च वसनं तत्तस्य वृतेष्वपि हि सेवेतैमांस्तु नियमान् ब्रह्मचारी गुरौ वसन् सन्नियम्यैन्द्रियग्रामं तवो वृद्धत्तमात्मनः नित्यं स्नात्वा शुचिः कुर्यात् देवर्षि पितृदर्पणम् देवताप्यर्चनं चैव समिदादानमेव च वर्जयेन्मधुमांसं च गन्धं माल्यं रसान् श्रियः सुक्तानि यानि सर्वाणि प्राणिनां चैव हिंसनम् अप्यङ्गमञ्जनं चाक्ष्णोरुबाणच्छत्रधारणं कामं क्रोधं च लोभं च नर्तनं गीतवादनं द्यूतं च जनवादं च परिवादं तदा अनृतं स्त्रीणां च प्रेक्षणालम्बमुपगादं परस्य च एकशयीदः सर्वत्र नरेदस्कन्दयेत् क्वचित् कामादिस्कन्दयन् रेदो हिनस्ति वृतमात्मनः स्वप्ने सिक्त्वा ब्रह्मचारी द्विजशुक्रमकामदः स्नात्वा अर्कमर्चयित्वा त्रिपुनर्मामित्यरुचं जपेद् उदकुम्भं सुमनसो घोषकृद्भृत्तिकाकुशान् आहरेत्यावदर्धानि पैक्षं चागरकश्चरेद् वेदयज्ञरकीनानां प्रशस्तानां स्वकर्मषु ब्रह्मचार्यागरेत्पैक्षं गृहेऽप्यप्रयतोऽन्वगम् गुरो गोकुले नविक्षेदनज्जातिकुलबन्धुषु अलावेद्वन्यकेकानं पूर्वं पूर्वं विवर्जयेत् सर्वं वापि चरेत् ग्रामं पूर्वोक्तानामसम्भवे नियम्य प्रयतो वाचमभिशस्तांस्तु वर्जयेत् दूरादाकृत्य समिधः सन्निधत्याद्विगायसी सायं प्रातश्च जुगुयात्ता विरग्निमतन्त्रितः अकृत्वा वैष्टचरणमसमित्यच्च पावकम् अनादुरः सप्तरात्रमवकीर्णीवृतं चरेत् वैक्षेण वर्तयेन् नित्यं नैगान्नादी भवेद् व्रती वैक्षेण वृतिनो वृत्तिरुपवासः समास्पृताः व्रतवद्देवदैवैद्य प्रत्ये कर्मण्यदर्शिवत् काममप्यर्थितो अस्नीयाद्वरदमस्य न लुप्यते ब्राह्मणस्यैव कर्मैतदुपदिष्टं मनीषिभिः राजन्यवैश्ययोस्त्वेवं नैतत्कर्म विधीयते चोदितो गुरुणा नित्यमप्रचोदित एव वा कुर्यादत्ययने यत्नमाचार्यस्य हितेषु च शरीरं चैव वाचं च बुद्धीन्द्रियमाणांसि च नियम्य प्राञ्जलिस्तिष्ठेद्वीक्षमाणो गुरोर्मुखं नित्यमुद्धृतपाणी स्यात् सात्वाचारः सुसंवृतः आस्यतामिति चौक्तः सन्नासीताभिमुखं गुरोः हीनान्नवस्त्रवेषः स्यात् सर्वदा गुरुसन्निधौ उत्तिष्ठेत् प्रथमं चास्य चरमं चैव संविशेत् प्रतिश्रावणसम्भाषे शयानो न समाचरेत् नासीनो न च पुञ्जानो न तिष्ठन्न पराङ्मुखः आसीनस्य स्थितः कुर्यादभिगच्छं स्तुतिष्ठतः प्रत्युद्गम्यद्वा व्रजतः पश्चाद्दावं स्तुतावतः पराङ्मुखस्याभिमुखो दूरस्थस्यात्यचान्तिकं प्रणम्य तु शयानस्य निदेशे चैव तिष्ठतः नीचं शय्या आसनं चास्य नित्यं स्यात् गुरुसन्निधौ गुरोस्तु चक्षुर्विषयेन यथेष्टासनो भवेत् नौदाकरेतस्य नाम परोक्षमपि केवलं न चैवास्यानुकुर्वीद गतिभाषितच्चेष्टितम् गुरोर्यत्र परिवादो निन्दा वा अभिप्रवर्तते कर्णौ तत्र पिदातव्यौ गन्तव्यं वा ततोऽन्यतः परिवादात् करो भवति स्वा वै भवति निन्दकः परिभोक्ता कृमिर्भवति कीडो भवति मत्सरी
दूरस्थो नार्चयेदेनं न क्रुद्धो नान्तिके स्त्रियाग यानासनस्तच्चैवैनम वरुग्याभिवादयेद् प्रतिवाते अनुवाते च नाशैद गुरुणा सह प्रतिवातानुवाते असंस्रवे चैव गुरोर्न किञ्चिदभिकीर्तयेत् गोस्वौष्ट्रयानप्रसादप्रस्तरेषु कटेषु च आसीद गुरुणा सार्धं शिलाफलकणौषु च गुरोर्गुरौ सन्निहिते गुरुवद्वृद्धिमाचरेत् न चानिसृष्टो गुरुणा स्वान् गुरूनभिवादयेत् विद्या गुरुष्वेवमेव निद्या वृद्धिस्वयोनिषु प्रतिषेधत्सु चाधर्मादिदं चोपदिशत्स्वभिः श्रेयस्सु गुर्वद्वृद्धिं नित्यमेव समाचरेत् गुरुपुत्रेषु चार्येषु गुरोश्चैव स्वबन्धुषु बालः समानजन्मा वा शिष्यो वा यज्ञकर्मणि अध्यापयन् गुरुसुतो गुरुवत्मानमर्गति उत्सादनं च गात्राणं स्नापनौच्छिष्टभोजने न कुर्याद् गुरुपुत्रस्य पादयोश्चावने जनं गुरुवत्प्रतिभोग्यागास्यु स्वर्णा गुरुयोषितः असवर्णास्तु सम्पूज्याः प्रत्युद्धानाभिवादनैः अभ्यज्ञनं स्नापनं च गात्रोत्सादनमेव च गुरुपत्न्यानकार्याणि केशानां च प्रसादनं गुरुपत्नी तु युवतिर्नाभिवाद्यैकपादयोः पूर्णविंशतिवर्षेण गुणदोषौ विजानताः स्वभाव एष नारीणां नराणामिह दूषणम् अधो अर्थान्न प्रमाद्यन्ति प्रमदाशु विभश्चितः अविद्वां समलं लोके विद्वां समपि वा पुनः प्रमदाग्युत्पदं नेतुं कामक्रोधवशानुगं मात्रा स्वस्त्रा दुहित्रा वा न विगित्ता शनो भवेत् बलवानिन्द्रियक्रामो विद्वां समपि कर्षति कामं तु गुरुपत्नीनां युवतीनां युवा भुविः विधिवद् वन्दनं कुर्यादसावगमिति ब्रुवन् विप्रोष्ट्यपादग्रहणमन्वगं चाभिवादनं गुरुदारेषु कुर्वीद सदां धर्ममनुस्मरन् यदा गणन् गणित्रेण नरो वार्यदि गच्छति तदा कुरु कदां विद्यां शुश्रूषुरदि गच्छति मुण्डो वा जटिलो वा स्यादथवा स्यात् सिगा जडः नैनं ग्रामे अभिनिं लोचेत् सूर्यो नाप्युदयात् क्वचित् तं चेदप्युदयात् सूर्यकशयानं कामचारदः निम्लोचेद्वा अप्यविज्ञानाज्ञवन्नुपवसेद्दिनं सूर्येण कपि निर्मुक्तः शयानोऽभ्युदितश्च शय अभिनुं लुप्तः प्रायश्चित्तमकुर्वाणो युक्तस्यान्मगतेन सा आचम्य प्रयतो नित्यमुपे सन्देशमाहितः शुचौ देशे जवञ्जप्यमुपासीद यथा विधिः यदि स्त्री यद्यवरजश्रेय किं सित्समाचरेत् तत्सर्वमाचरेद्युक्तो यत्र चाश्चरमेण मनः धर्मार्था उच्यते श्रेयः कामार्थौ धर्म एव च अर्थ एवैकवा श्रेयस्त्रिवर्ग इति तु स्थितिः आचार्यश्च पिता चैव माता भ्राता च पूर्वजः नार्थेनाप्यवमन्तव्या ब्राह्मणेन विशेषतः आचार्यो ब्रह्मणो मूर्ति पिता मूर्ति प्रजापतेः माता पृथिव्या मूर्तिस्तु भ्राता स्वमूर्तिरात्मनः यं माता पितरौ क्लेशं सकेते सम्भवेणुरां न तस्य निष्कृतिः शक्या कर्तुं वर्षशतैरपि तयोर्नित्यं प्रियं कुर्यादाचार्यस्य च सर्वदा तेष्वेव त्रिषु दुष्टेषु तव सर्वं समाप्यते तेषां त्रयाणां शुश्रूषा परमं तव उच्यते न तैरनप्यनुज्ञातो धर्ममन्यं समाचरेत् त एव हि त्रयो लोकास्त एव त्रय आश्रमाः त एव हि त्रयो वेदास्त एव उक्तास्त्रयो अग्नयः पिता वै गार्गवत्यो अग्निर्माता अग्निर्दक्षिणस्पृतः गुरुरागवनीयस्तु स अग्नित्रेधा गरीयसी त्रिष्वप्रमाद्यन्नेतेषु त्रीन् लोकान् विजयद्गृही दीप्यमानः स्ववपुषा देववद्दिवि मोदते इमं लोकं मातृभक्त्या पितृभक्त्या तु मध्यमं गुरुशुश्रूषयो त्वेवं ब्रह्मलोकं समश्नुते
सर्वे तस्यादृता धर्मा यस्यैते त्रय आदृताः अनादृतास्तु यस्यैते सर्वास्तस्या बलाः क्रियाः यावत्त्रयस्ते जीवेयुस्तावत् नान्यं समाचरेत् तेष्वेव नित्यं शुश्रूषां कुर्यात् प्रियहिते रतः तेषामनुपरोधेन पारत्यं यद्यदाचरेत् तत्तन्निवेदयेत्तेभ्यो मनोवचनकर्मभिः त्रिष्वेदे श्रुतिकृत्यं हि पुरुषस्य समाप्यते एष धर्मः परः साक्षादुपधर्मो अन्य उच्यते श्रद्धदानः शुभां विद्यामादधीतावरादभिः अन्यादपि परं धर्मं श्रीरत्नं दुष्कुलादभिः विषादप्यमृतं ग्राह्यं बालादपि सुभाषितम् अमित्रादपि सद्वृत ममेद्यादपि काञ्चनं स्त्रियो रत्नान्यतो विद्याधर्मः शौचं सुभाषितं विविधानि च शिल्पानि समादेयानि सर्वतः अब्राह्मणा दत्यायनमापत्काले विधीयते अनुव्रज्ञा च शुश्रूषा यावदत्यायनं गुरोः नाब्राह्मणे गुरौ शिष्यो वासमाद्यन्तिकं वसेत् ब्राह्मणे वा अननूचाने काङ्क्षन् गतिमनुत्तमाम् यदि त्वात्यन्तिकं वासं रोचयेद गुरोः गोकुले युक्तः परिचरेदेन मा शरीरविमोक्षणात् आसमाप्ते शरीरस्य यस्तु शुश्रूषते गुरुं स गच्छत्यज्ञसा विप्रो ब्रह्मणः सत्मशाश्वतम् न पूर्वं गुरवे किंचिदुपकुर्वीद धर्मविद् स्नास्यं सुगुरुणा अज्ञप्तः शक्त्या गुरुव्रतमाकरेत् क्षेत्रं हिरण्यं कामस्वं छत्रौ बाणगमासनं छत्रो बाणगमन्ततः धान्यं शाकं च वासं श्रीगुरवे प्रीतिमापकेत् आचार्ये तु कलु प्रेते गुरुपुत्रे गुणान्विते गुरुदारे शपिण्डे वा गुरुवद् वृद्धिमाचरेत् यदेष्वविद्यमानेषु स्थानासनविकारवान् परियुज्ञानो अग्निशुश्रूषां साधयेद्देहमात्मनः एवं चरति यो विप्रो ब्रह्मचर्यमविप्लुतः स गच्छत्युत्तमस्थानं न चैह जायते पुनः हरिः ओम्।